अनित्यदृश्येषु विविच्य नित्यं तस्मिन् समाधत्त इह स्मलीलया विवेकवैराग्यविशुद्धचित्तं विवेकवैराग्यविशुद्धचित्तं योऽसौ विवेकी तमहं नमामि योऽसौ विवेकी तमहं नमामि विवेकजानन्दनिमग्नचित्तं विवेकदानैक विनोदशीलं विवेकभासा कमनीयकान्तिं विवेकभासा कमनीयकान्तिं विवेकिनं तं सततं नमामि विवेकिनं तं सततं नमामि ऋतं च विज्ञानमधिश्रयत्य निरन्तरं चादिमध्यान्तहीनं सुखं स्वरूपं प्रकरोति यस्य सुखं स्वरूपं प्रकरोति यस्य आनन्दमूर्तिं तमहं नमामि आनन्दमूर्तिं तमहं नमामि सूर्यो यथान्धं हितमो निहन्ति विष्णुर्यथा दुष्टजनाञ्चिनोति तथैव यस्याखिलनेत्रलोभं तथैव यस्याखिलनेत्रलोभं रूपं त्रितापं विमुखीकरोति रूपं त्रितापं विमुखीकरोति तं देशिकेन्द्रं परमं पवित्रं विश्वस्य पालं मधुरं यतीन्द्रं हिताय नॄणां नरमूर्तिमन्तं हिताय नॄणां नरमूर्तिमन्तं विवेक आनन्दमहं नमामि विवेक आनन्दमहं नमामि नमः श्री यतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे।